अभिवादये अहमस्मि सुनील जोशी अत्र भवतां भवतीनाञ्च स्वागतं दूरदर्शन वार्ता प्रसारणे अस्मिन् अथ वार्ताः। पेरिस जलवायु परिवर्तन सम्मेलनस्य सन्देहे अन्तिमं प्राक् विवरणं तत्तत् सहभागी देशेभ्यः निभालनार्थं प्रदत्तम्। फ्रांस देशस्य विदेशमन्त्रिणा लारा फेबियस वर्येण विवरणम् एतत् प्रस्तुवता प्रोक्तं यत् एतद्धि धरायाः विवर्धमानं वैश्विकं तापमानं नियन्त्रयितुम् ऐतिहासिक उपायत्वेन क्रियान्वयनं करिष्यते। अनेन एतदपि प्रोदीरितं यत् विवरणे अस्मिन् पृथिव्याः तापमानं 2 डिग्री सेल्सियस् तोपि न्यूनं विधातुं प्रतिबद्धता प्रकटिता वर्तते। युगपदेव हानिकरवातोत्सर्जनम् अल्पीकर्तुमपि प्रतिबद्धता कृतास्ति। राष्ट्रपतिः श्री प्रणब मुखर्जी शनिवासरे कोलकाता चेम्बर्स ऑफ कॉमर्स इत्यस्य 85-100 वर्षपूर्ति समारोहम् उदघाटयत्। अवसरे अस्मिन् सम्भाषमाणः राष्ट्रपतिः श्री मुखर्जी प्रावोचत् यत् प्रवर्तमाने वर्षे सकलगृहोत्पाददरेषु वृद्धिः जायते। अनेन निवेशसंवर्धन कार्येषु प्रशासनस्य भूरि प्रशंसा विहिता। राष्ट्रपतिः पश्चिमबंगालस्य 3 दिवसीय यात्रायां वर्तते। उपराष्ट्रपतिः हामिद अंसारी गतदिने तुर्कमेनिस्तानस्य राष्ट्रपतिना गुरबंगुली बेरदीमुहम्मदोव इत्यनेन साकं परिचर्चाम् अकरोत्। अत्रावसरे शिलातेलमन्त्रिणं धर्मेन्द्रप्रधानं समेत्य नैके गणमान्याः तत्र उपातिष्ठन्। उपराष्ट्रपतिना हामिद अंसारिणा अशगाबादनगर्याम् एकं सम्मेलनमपि सम्बोधितम्। अद्य असौ तत्रत्यं मैरी इति प्राचीननगरं प्रयास्यति, यत्र हि असौ 7.6 अर्बुद डॉलर मूल्यात्मिकायाः तापी गैस परियोजनायाः आधारशिलास्थापना समारोहे भागं भजिष्यति। रघुपति राघव राजा राम पतित पावन सीताराम ईश्वर अल्लाह तेरे नाम सबको सन्मति दे भगवान। वित्तमंत्री अरुण जेटली वस्तु सेवा कर दरं संविधान संशोधन विधेयके सम्मेलयितुं पराकरोत्। जेटलिना भणितं यत् कांग्रेस दलेन निज प्रशासनकालिक वित्तमन्त्रिणः पी चिदम्बरस्य जीएसटी परिषदश्च प्रस्तुतो विवाद समाधान प्रस्तावः स्वीकर्तव्यः। अनेन एतदपि उदीरितं यत् सन्दर्भे अस्मिन् कांग्रेस दलं साहाय्यम् आचरिष्यति चेत् राष्ट्रम् अग्रे गमिष्यति, न समर्थयति चेदपि राष्ट्र विकासः अनारतं शिखरम् आरोहिष्यते। सम्प्रति द्रुतवार्ताः। प्रधानमंत्री नरेंद्र मोदी शिंजो आबे वर्यस्य वाराणस्यां दशाश्वमेधघट्टे गंगा आरार्तिक कार्यक्रमे सहभागं कृतवन्तौ। अवसरेऽस्मिन् गंगातटं भीषं सुसज्जितम् आसीत्। प्रधानमन्त्रिणः नरेंद्र मोदिना जापान प्रधानमन्त्रिणः शिंजो आबे वर्यस्य च मध्ये दिल्ल्याः हैदराबाद भवने वार्षिकं शिखरोपवेशनं सम्पन्नम्। अवसरेऽस्मिन् उभाभ्यामपि असैन्य परमाणुर्जा सहमतिपत्रं हस्ताक्षरितम्। प्रधानमन्त्रिणा मोदिना जापान नागरिकाणां कृते आगामि वर्षस्य मार्च मासस्य प्रथमदिवसात् प्रभृति वीजा इति आगमनानुमतिपत्रस्य सौविध्यम् उद्घोषितम्। भारत जापान व्यापार नेतृत्व मंचः मोदी आबे वर्याभ्यां संबोधितः। अत्रावसरे शिंजो आबे वर्येण मोदिनः आर्थिक नीतिं प्रशंसता तस्य कार्यशैली तीव्रगामी बुलेट रेल यानेन समम् उपमिता। संयुक्त राष्ट्रसंघस्य महासचिवेन वान की मूनेन सर्वे देशाः अध्यर्थिता यत् ते मानवतायै जलवायु परिवर्तन विषये जागरूकी भवन्तु। केन्द्रीय गृहमंत्री राजनाथ सिंह विजयवाड़ायाम् आयोजिते 26 दक्षिण क्षेत्रीय सम्मर्शोपवेशने केन्द्रस्य परियोजनानां कार्यान्वयनस्य दिशि सञ्जातोन्नतिं समैक्षत। तमिलनाडौ कन्याकुमारी तिरुनेलवेल्ली थुथुकुडी चेति क्षेत्रेषु वृष्टेः नैयून्यकारणेन सुरक्षोद्धारकार्याणि सजवं विधीयन्ते। ऋतुविज्ञान विभागेन तत्र भूरि वृष्टिः अतोपि अनुमान्यते। झारखंडे त्रिस्तरीय पंचायत निर्वाचनानाम् अन्तिमः चरणः गतदिने अवसितः। निष्पक्षं भयमुक्तं च मतदानम् अनुष्ठातुं तत्र भूरि सुरक्षाबलानि नियुक्तानि आसन्। सऊदी अरब देशे गतदिने ऐतिहासिकं नूतन परिवर्तनम् अविदिष्टम्। तत्र हि प्रथमवारं महिलाभिः न केवलं मताधिकारस्य प्रयोगः कृतः अपितु प्रत्याशित्वमपि निर्व्यूढम्। डिस्कस थ्रो इति स्पर्धायां भारतस्य विकास गौड़ा आगामि वर्षीय रियो ओलंपिक स्पर्धायै योग्यतापादनम् अकरोत्।
वार्ता संस्करणम् एतत् सम्पद्यते अधुना अभिनववार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् मङ्गलम्।